गुड मॉर्निंग स्टूडेंट्स। तेबे आमे पिले मास के 11 रो सब जाक क्वेश्चन डिस्कशन करि साइतिले वर्तमान मास के 12 रो समस्त क्वेश्चन हम माने देखिबा। ते मास के 12 रो ग्रुप बी रो प्रथम प्रश्न अछि अनुवादकस्य किम लक्षणम। लक्षणम किम भवेत्। तले अनुवादकः काव्यिक शैलीयुक्तः संस्कृति परंपरायाः संरक्षकः तथा व्याकरण शास्त्रस्य प्रखर ज्ञाता भवेत्। स्मरण शक्तेः विना अनुवाद प्रकल्पस्य सम्यक् साधनम् असम्भवम्। अनुवादकः स्वयं गवेषकरूपेण मूललेखकस्य लेखनीम् अनुकुर्यात्। अनुवादकः पाठकः अपि व्यक्तिगत समीक्षाधारेण मूलग्रन्थस्य समाजोपयोगिनम् अनुवादं कुर्यात्। केवलं पदानुपद अनुवादेन अनुवादस्य सार्थकता न लभ्यते, अपि तु ग्रन्थेषु पाठक उपयोगे काव्यिक शैल्यां मूलभाषायाः भिन्नरपि प्रकृष्ट उपस्थापनं भवति। अनुवादस्य लक्ष्यम् अस्ति भाषा संस्कृतेः आदानप्रदानं। तदर्थं यदि मूलभाषा शब्दादीनामपि परिवर्तनम् आवश्यकम्, अनुवादकः यथोचित परिवर्तनं कुर्यात्। ହେଲା ପିଲେ। ତାପରେ ନେକ୍स्ट प्रश्न ଅଛି कारकं कतिविधं तेषां विषये संक्षेपेण लिख। कारकं षड्विधं भवति यथा कर्तृकारकं। तेबे क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात्। कर्मकारकं कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। करणकारकं क्रियासिद्धौ प्रकृष्ट उपकारकं करणसंज्ञं स्यात्। संप्रदानकारकं दानस्य कर्मणा यम् अभिप्रैति सः संप्रदानसंज्ञः स्यात्। अपादानकारकम् अपायः विश्लेषः तस्मिन् साध्ये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात्। आउ अधिकरणकारकं कर्तृकर्म द्वारा तन्निष्ठ क्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यात्। तापरे नेक्स्ट प्रश्न अछि कि निम्नोक्त श्लोकस्य रोमान लिप्यन्तरीकरणं माने डायरेक्टिकल ट्रांसलिटरेशन कुरुत। हरिस्त्वामाराध्य प्रणत जन सौभाग्य जनना पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्वेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां। तेबे याकु पिले जो रोमान लिप्यन्तरीकरण ए भलिया हबो ताकु देखिकरी लेखियो ठीक ठीक। तापर देछि संपादनस्य माने एडिटिंग कति भेदाः सन्ति सप्रसंगं व्याख्यात। तेबे संपादनस्य मुख्यतः पंचभेदाः सन्ति। ते यथा विकासात्मक संपादनं, मूल्यांकन संपादनं, सामग्री संपादनं, पंक्ति संपादनं और पिले प्रतिलिपि संपादनं। ताले विकासात्मक संपादनं लेखन प्रक्रियायाः प्रारंभिक चरणे भवति। वैचारिक संपादनं पाण्डुलिपि संपादनं वा अस्य परं नाम। आ मूल्यांकन संपादनं एतत् संपादनं तदा क्रियते यदा संपादकः संरचना पूर्णता प्रवाह लेखनस्य गुणवत्तानां मूल्यांकनं करोति। आ सामग्री संपादनम् अस्य संपादनस्य अपरं नाम पूर्ण संपादनं मूल संपादनं वा। आ पंक्ति संपादनं नाम अस्य संपादनस्य अपरं नाम व्यापक संपादनम्। आ प्रतिलिपि संपादनं यदा पाण्डुलिपेः पूर्णता जायते तदा तस्याः अपरम् एकं संपादनमपि भवति, येन संपादकस्य अनन्तरमपि तस्याः गुणवत्ता भविष्यति। तबे यह हला प्रतिलिपि संपादनम्। तापरे ग्रुप सी रो प्रथम प्रश्न देछि अनुवादस्य कति पद्धतयः सन्ति। तबे अनुवादस्य मुख्यतया अष्टौ पद्धतयः सन्ति। ताः यथा पदपदानुवादः एवं विधः अनुवादः मुद्रितानुवादरूपेण प्रसिद्धः। अत्र मूलभाषायाः पदक्रमानुयायी अनुदितभाषासु प्राप्ताः साधारणार्थानां पदगतसंयोजनं भवति। अभावानुवादः अत्र अनुवादे मूलभाषायाः पदानाम् अनुदितभाषायाः समानार्थकपदैः भाषान्तरीकरणं भवति, परन्तु अत्रापि अभिधानिक शब्दानाम् अनुदितशब्दैः सह अर्थगतसाम्यं लक्ष्यते, न तु रूपगतसाम्यम्। यथार्थानुवादः अत्र मूलभाषायाः शब्दार्थगतसाम्यं निर्धार्य अनुदितभाषायां यथावत् व्याकरणपद्धतिमनुसृत्य शब्दानाम् अनुवादः क्रियते। वाक्यार्थ अनुवादः काव्यिक तत्त्वानां संपूर्ण उपयोगः अर्थगत साम्याधारेण अनुवादित भाषासु प्राप्तः शब्दानां प्रयोगः वाक्यार्थ अनुवादस्य वैशिष्ट्यम्। यथोचित अनुवादः एषः मुक्तानुवादस्य प्रकारः अस्ति। अत्र कथावस्तु पात्रपात्राणि इत्यादीनि मूलग्रन्थसदृशानि सन्ति। मुक्तानुवादः मूलग्रन्थस्य कथावस्तुभावविहीनः संपूर्ण भिन्ने भवति। लोकोक्ति अनुवादः लोकोक्ति अनुवादे मूल लोकोक्त्याः वार्तामात्रम् अनुदित भाषासु प्राप्यते। समय समय अनुदित भाषायाः लोकोक्तीनां प्रभावे परिलक्ष्यते।
संवादित अनुवादः संवादित अनुवादः मूलग्रन्थस्य प्रासंगिकार्थं पाठकग्राही भाषायां सुष्ठुतया उपस्थापयति। ठीक अछि। तापरे सेकेंड प्रश्न देछि लिप्यन्तरणं बा ट्रांसलिटरेशन किम सोदाहरणं वर्णयत। तबे लिप्यन्तरणम् एकं पदम् एकस्याः भाषायाः वर्णमालातः अन्यस्याः भाषायाः वर्णमालायां स्थानान्तरीकरणस्य एका प्रक्रिया अस्ति। लिप्यन्तरणं विदेशी भाषायां शब्दान् उच्चारयितुं सहायतां करोति। यथा उदाहरणं पुण्यमय भारतवक्षचिल अलौकिक ज्ञान शक्ति संपन्नेषु पुरुषेषु जितमार्तण्डकोटिप्रभः पुण्यपीयूष संपात प्लावितन्तःकरणः तीव्रतप संवेदन बलस्तरीकृता ज्ञानकोलाहलः वपुर्ज्योतिः संचूर्णित सहस्रमनोभवरूपः किरीटिपारावरविधौतपदारविन्दः निष्कम्पसङ्कल्प उद्दामः सन्न्यासी शिरोमणिः महिमोज्ज्वलः आराध्यचरितः स्वामी विवेकानन्दः विततायां कलिकतायां विशालपाण्डित्यवतः विश्वनाथदत्तस्य आत्मजः 63+अष्टादशशतसंवत्सरे जनवरी मासस्य 12 दिनाङ्के भुवनेश्वरी देवी गर्भसम्भवः धन्या भारत भूप्रकाश प्रकाम वसुधा धन्या च तत्संस्कृति इति श्रुतिं परिपुष्णाति स्म। तबे याको प्ले रोमान लिपि लिप्यन्तरीकरण कराहेछि याको देखि देखि लिखिबो। तापर प्ले नेक्स्ट प्रश्न अछि लेख संशोधनस्य। ठीक है, तो मु आथरे देखै दोछि प्ले नले कटि थिबो हैला याको स्क्रीनशॉट नेगिरि ये कर दबो। तेबे लेख संशोधनस्य माने प्रूफ रीडिंग चिन्हानि वर्णयत। तेबे अनेक प्रकार चिन्ह अछि पिले से चिन्ह वाला देखि देखि लिखिबो को चिन्ह पिले कोन कोथि पय व्यवहार करायछि एवडा का कहया किछ आवश्यक नै पिले हैला। तेबे एई भଳି भाबरे त मन ताको देखि देखि लिखिबो। ठीक अछि बस एति। तापरे पाण्डुलिपि संपादनस्य माने मैन्युस्क्रिप्ट्स विविधानि चरणानि व्याख्यात। तेबे हस्तलिखितं पुस्तकं पाण्डुलिपिः इति कथ्यते। भारतस्य अमूल्य निधिः भवति पाण्डुलिपिः। पाण्डुलिपिः एकस्य विदुषः ज्ञान प्रासंगिक स्रोतसाम् एकत्रीकरणस्य क्षमतां दर्शयति। पाण्डुलिपि संपादनस्य विविधानि चरणानि सन्ति तानि यथा सामान्य संरचना। ठीक अछि। परिचय अध्यायात् प्रारभ्यते ग्रन्थस्य सम्पूर्णः परिचयः अध्यायेषु संक्षेपणीयः ततः स्वकार्यस्य सम्पूर्ण रूपरेखा प्रस्तुतव्या। और सहकर्मिभिः सह चर्चा ग्रन्थस्य सम्पादन समये सहकर्मिभिः सह चर्चा कर्तव्या येन ग्रन्थे त्रुटीनां मार्जनं भविष्यति। और उद्धरणानां स्पष्टतायाः च निरीक्षणम्। ग्रन्थे प्रदत्तानाम् उद्धरणानाम् अवश्यं निरीक्षणं कर्तव्यं तथा स्पष्टतायाः उपरि अपि ध्यानं दातव्यम्। और वर्तनी विरामचिह्नानां पुनरवलोकनं। कदाचित् वर्तनी कारणात् विरामचिह्न कारणात् अनर्थमपि प्रकटितं भवति अतः तेषां पुनरवलोकनम् अवश्यं कर्तव्यम्। और शैली अनुच्छेदयोः संगठनं। शैली यथा शुद्धा बोद्धव्या परिष्कृता स्यात् तथा ध्यानं दातव्यम्। अनुच्छेदानाम् अपि संरचना सम्यक्तया कर्तव्या। और अंतिम स्पर्शः अंतिमे संपूर्णां पाण्डुलिपिं पुनरवलोक्य परिसमाप्तिः कार्या। ठीक अछि। तापरे ग्रुप डी रा प्रथम प्रश्न देछि अनुवादस्य वैशिष्ट्यम् और पद्धतिं च लिखत। ते भाषा जगति अनुवादः प्राथमिक स्तरीय कार्येषु परिगणितः। भाषा मनुष्यस्य भावनायाः निरन्तर प्रयासस्य फलस्वरूपम्। अनुवादः भिन्न भिन्न साहित्येषु समुपलब्धः ज्ञानसमुच्चयानां कोशस्वरूपं भवति। पदानुपद अनुवादः सम्यक् अनुवादस्य बोधकः न भवति। अपरं तु मूलग्रन्थस्य भावानुवादस्य सार्थक प्रतिफलनम् अनुवादस्य उपलब्धिः सफलतां प्रतिपादयति। और अनुवाद प्रकल्पस्य अनेकानि कारणानि सन्ति तन्मध्ये संस्कृतपरम्परायाः विश्लेषणं विविध साहित्येषु आविष्कृतं भाषागत सामञ्जस्यत्वं मौलिकरचयितॄणां कल्पनासंकलनस्य साकार अनुभूतिः इत्यादीनि प्रधानानि। यद्यपि साम्प्रतिकयुगे अनुवादः अनुवादकानाम् अनुवादे योगदानम् अविस्मरणीयं प्रशंसनीयं च भवति। बहवः विद्वांसः अनुवाद समये मौलिकरचनायाः मर्मार्थे स्वबुद्ध्या परिवर्तनं कुर्वन्ति। परन्तु तस्मात् अनुवादकारणात् अनादिकालपर्यन्तं जनसमाजः मौलिकरचनां प्रति वितस्पृहः भवति। अतः अनुवादकाः अनुवादसमये सावधानतया समययत्नानुसारं साहित्यिक अनुवादं कुर्युः।
हौ अनुवादमाध्यमेन भारतीयसाहित्यस्य विविधताः एकताः च वयं ज्ञातुं शक्नुमः। विभिन्नभाषाणां रचनाकाराणाम् अखिलभारतीयपरिचयः तदा एव सम्भवति यदा तेषां रचनानाम् अन्यभाषाभिः अनुवादः भवति। तापर लास्ट प्रश्न अच्छी प्ले संस्कृत भाषा अनुवादम कुरुत तो गोटे इंग्लिश पैसेज दे देछि इन एंशिएंट संस्कृत लिटरेचर हिस्टोरी इन द मॉडर्न सेंस ऑफ द टर्म इज नॉट टू बी फाउंड इट आइदर मॉर्स इन माइथोलॉजी और बिकम्स फॉर द मोस्ट पार्ट ठीक अच्छे प्ले indistinguishable from it. Hence, although the Raghuvansa is based on a historical material, the latter is so slender that it can be disposed of in a few lines. Briefly summarized, it amounts to this: that in the Solar dynasty that ruled at Ayodhya, there were four great kings. Yatha Dilip, Raghu, दिलीप रघु आउ किए अज होइथियो बोधे हला कोडे गला दिलीप रघु अज एंड दशरथ आफ्टर दिस केम राम द ग्रेट सॉरी हला ग्रेटेस्ट पिले हबो द ग्रेटेस्ट ऑफ ऑल एंड द incarnation of a divine Vishnu. After him came 24 kings, the last king Agnivarna, who died without issue, leaving his queen Encinti. The account of the solar race must have been a matter of common knowledge in the times of Kalidas, but with certain embellishments, it had been already presented in narrative form by the authors of the various Puranas, and in a particular by Valmiki, the author of the celebrated epic Ramayana. ठीक है यार पे संस्कृत अनुवाद लिखाई टिके प्राचीन संस्कृत साहित्ये आधुनिक अर्थे इतिहासः नोपलभ्यते एषः पौराणिक कथासु विलीनः भवति उत अधिकांश भागाय अस्मात् अप्रभेद्यः जायते अतः यद्यपि रघुवंशम् ऐतिहासिक सामग्रीणाम् उपरि आधारितं तथापि उत्तरार्धम् एतावत् निन्दितं वर्तते यत् कतिपयैः वाक्यैः अपसारितम् अपि कर्तुं शक्यते